आगे जय जगन्नाथ। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। ओम श्री परमात्मने नमः। अथो पंचदशो अध्यायः श्री पुरुषोत्तम योगः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखमस्मथं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्च ऊर्ध्वं प्रसृताश्च शाखा गुणः प्रवृद्धा विषयप्रवालः। अधश्च मूलानि नु सन्ततानि कर्मानुबन्धेन मनुष्य लोके नित्याभिनिवृतकामाः। तुर्यो न शशाङ्को न पावकः यद्गत्वा धनमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तस्तं वापि पुण्यानं वा गुणान्वितं स्मते। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। वेदैश्च सर्वैरहमेव विद्यो वेदविदेव चाहम्। द्वावैवं पुरुषो लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि गुणस्थोऽक्षर उच्यते। उत्तमः पुरुषस्तन्य परमात्मेतद्रावुतः यो लोकत्रये भावेन भारत इति गुह्यतमं शास्त्रमेन धातां पूर्णब्रह्मणो वासोनेतायज्ञैः ऋतेन त्वं कर्मं कामाः।